ॐ देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्द्रेशमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतैतु यद्वाग्वदन्त्यविचेतनानि राष्ट्रीदेवानान्निशसादमन्द्रा चतस्र ऊर्जन्दुदुहेपया गुंसि क्वस्विद्दस्याः परमञ्जगाम अनन्तामन्ता दधि निर्मिता महीं यस्यां देवा अदधोर्भोजनानि एकाक्षरान् द्विपदा गुं षट्पदाञ्च वाचन् देवा उपजीवन्ति विश्वे वाचन् देवा उपजीवन्ति विश्वे वाचं गन्धर्वाः पशवो मनुष्या वाचीमा विश्वा भुवनान्यर्पिता सा नो हवञ्जुषतामिन्द्रपत्नी वागक्षरं प्रथमजारुतस्य वेदानां मातामृतस्य नाभिः सा नो जुषानोपयज्ञमागात् अवन्ती देवी सुहवामे अस्तु या मृषयो मन्त्रकृतो मनीषिणः अन्वैचन्देवास्तपसाश्रमेण तान् देवीं वाचगुं हविषा यजामहे सा नो ददातु सुकृतस्य लोके चत्वारि वाक्परिमिता पदानि तानि विदुर्ब्राह्मणाये मनीषिणः गुहात्रेणि निहितानिङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति ॐ शान्ति शान्ति शान्तिः।